सर्वशक्तिमते परमात्मने श्रीरामाय नमः। सर्वशक्तिमते परमात्मने श्रीरामाय नमः। सर्वशक्तिमते परमात्मने श्रीरामाय सर्वशक्तिमते परमात्मने श्रीरामाय नमः। सर्वशक्तिमते परमात्मने श्रीरामाय नमः। सर्वशक्तिमते परमात्मने श्रीरामाय गुरुर्देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। परं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चनितं शरण्यं प्रत्यार्थिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम् चरणारविन्दं नमः। आचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे वेदविभागिने व्योमवत् व्याप्तदेहाय दक्षिणामूर्तये नमः। आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं कुमारम्भां शङ्कराचार्यस्य मध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् आचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। चरणकमलेभ्यो नमः। निरान्दस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीगुरवे नमः। गुरुर्विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। आकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। महादेव त्राहि मां शरणागतः जन्म मृत्यु जरा व्याधि पीडितं कर्म बन्धने पीडितं कर्म बन्धने। ॐ करारविन्देन पदारविन्दं मुखारविन्देन विनिवेशयन्ति अम्बटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वातात्मजं वानरयूथमुख्यं श्रीरामदूतां शरणं प्रपद्ये। रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये। सारहारधवलाया शुभ्रवस्त्रावृताया वीणावरदण्डमण्डितकराया श्वेतपद्मासनाया ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता मां पातु सरस्वतीं भगवतीं निःशेषजाढ्यापहाम्। विसकिरणन्त वीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना विमुक्तिहेतुः। ॐ या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो। या देवी सर्वभूतेषु रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। चरणादिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणता स्मताम् अस्मताम्। मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्रे स्वाहा स्वधा नमोऽस्तु ते। स्वधा नमोऽस्तु ते। ॐ जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रिण नमोऽस्तु ते। नमोऽस्तु ते। ॐ सर्वचैतन्यरूपां तमाद्यां विद्यां च धीमहि बुद्धिं यो नः प्रचोदयात्। पदारविन्दं मुखारविन्देन विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं मनसा स्मरामि। ललाटपटले वक्षस्थले कौस्तुभं न्यासाग्रे वरमार्तिकं करतले करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितां कण्ठे च मुक्ता स्थितौ विजयते गोपालचूडामणे। द्वेष्टितो विजयते गोपालचूडामणि। ॐ बर्हापीडं नटवरवपुः कर्णयो कर्णिकारं बिभ्रद्वास कनकपिशं वैजयन्तीं च बालां रन्ध्रान् वेणोरधरसुधया पूरयन् गोपवृन्दये वृन्दारण्यं गीयते सद्गीतगीयते। ॐ आय नमः। वंशे विभूषितकरा नवनीरदाभा त्वम्बराद्रोणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं त्वदीयपदपङ्कजरञ्जरान्ते अद्यैव मे विशतु मानसराजहंस प्राणप्रयाणसमये कफवातपित्तै कण्ठाविरोधन विरोधनविदो स्मरणं कुतस्ते। ॐ कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमो नमः। श्रीबालमुकुन्दाय नमः। श्रीराधाकृष्णाभ्यां नमः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। युक्तं नित्यं योगिना कामदं मोक्षदं चैव ओंकाराय नमो नमः। नमो नमः। ॐ हरिः ॐ माया सा पद्मासनस्था विपुलकटितटे पद्मपत्रायताक्षे गम्भीरावर्तनाभिभरणमिता शुभ्रवस्त्रोत्तरीया या लक्ष्मीर्दिव्यरूपैः मणिगणखचितैः स्नापिता हेमकुम्भैः सा नित्यं पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता या श्रीस्वयं सुकृतिनां भवनेष्वलक्ष्मीं पापात्मनां हृदयां हृदयेषु बुद्धिः श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नताः स्म परिपालय देवि विश्वाम्। स्वं भगवते श्री महाकाली महालक्ष्मी महास्वरूपिणी श्रीयन्त्राधिष्ठातृदेव्यै नमः। ध्यानार्थे पुष्पाणि समर्पयामि। राजराजेश्वर्यै नमः। ॐ केशवाय नमः। माधवा पवित्रो वा सर्वावस्थां गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरः शुचिः पुण्डरीकाक्ष पुनातु। केशवाय नमः। माधवाय नमः। गोविन्दाय नमः। ऋषिकेशाय नमः। मधुसूदनाय नमः। शङ्कर्षणाय नमः। अच्युताय नमः। ॐ दीपं करोतु कल्याणम् आरोग्यं धनसम्पदां बुद्धिविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति नमोऽस्तु ते। ज्योति जनार्दन इव मरुतु मे पापमङ्गलं दीप नमोऽस्तु ते। हरिः ओं भगवते श्री नन्देश्वरदेवाय नमः। हरिः ओं भगवते श्रीमनसाम्ब सदाशिवाय नमः। श्रीनलिनेश्वराय नमः। हरिः ओं नमः शिवाय गुरवे सच्चिदानन्दमूर्तये निष्प्रपञ्चाय शान्ताय निरलम्बाय तेजसे। हरि ओं भगवते श्रीनन्देश्वराय नमः। ॐ वीरभद्राय नमः। ॐ स्वामी कार्तिकेयाय नमः। ॐ कुबेराय नमः। ॐ कीर्तिमुखाय नमः। ॐ नागराजाय नमः। ॐ त्रिशूलाय नमः। अस्त्राय नमः। सर्वेभ्यो शिवगणेभ्यो नमः। ध्यानार्थे पुष्पाणि समर्पयामि, अक्षतानि च समर्पयामि नमः। संभवाय च मयो भवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय आं सदाशिवाय नमः। ध्यानार्थे पुष्पाणि सुमानि समर्पयामि, बिल्वपत्राणि च समर्पयामि। भगवते श्रीनलिनेश्वराय नमः। पादयोः पाद्यं समर्पयामि, हस्तयोः अर्घ्यं समर्पयामि, मुखे आचमनीयं जलं समर्पयामि, सर्वाङ्गेषु स्नानीयम्। हरिः ॐ पयः पृथिव्यां पयो खदेकोपयो दिव्यान्तरिक्षे पयोधाः पयस्वतेः प्रदर्शः शान्तु मह्यं पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं, शुद्धोदकस्नानान्ते आचमनीयं जलम्। हरिः ॐ दधिक्रामणो अकारिकं जुषस्य वाजिनः सुरभिनो मुखाकृतुङ्गायुगुङ्कितारिकतवते श्रीनिर्णेश्वराय नमः। स्नानान्ते शुद्धोदकस्नानम् आचमनीयं जलं समर्पयामि। समुत्पन्नं सर्वसन्तोषकारकं मृतं तुभ्यं प्रदास्यामि। स्नानार्थम् आचमनीयं जलं समर्पयामि। ॐ मधुवातारितायते मधुचरं च सिन्धवः माधुर्णः सन्तोषदेहि मधुनुक्तमुतो खसो मधुमत्पार्थिवगुङ्ग्रजः मधुदेवरसुनः पिता मधुमानो बृहस्पतिर्मधुमाम् अस्तु सूर्यः माधुरिका भवन्तु नः। तथा शुद्धोदकस्नानम् आचमनीयं जलं समर्पयामि। इक्षुरसमुद्भूतां शर्करां पुष्टितां शुभां मरापहारिकां दिव्यां स्नानार्थं पृथिवीं शुद्धोदकस्नानम् आचमनीयं जलं समर्पयामि। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति शस्त्रौतसः सरस्वती तु पञ्चधासो देशे भवत्सरित। पञ्चामृतस्नानं समर्पयामि। शुद्धोदकस्नानम् आचमनीयं जलं समर्पयामि। हरिः ॐ श्रेष्ठते लक्ष्मीशपज्ञां बहोरात्रे पार्श्वे नारायणुपमसिनोऽभ्यातम् कम्मैकानन्दतः आचमनीयं जलं समर्पयामि। सर्वोपचारार्थे गन्धाक्षपुष्पाणि समर्पयामि। उत्तरनिर्माल्यं विसृज्य पुनश्च गन्धाक्षपुष्पेण सम्पूजयेत। भगवते श्रीनलिनेश्वराय नमः। अमृताभिषेकस्नानं समर्पयामि। ततः अमृताभिषेकः। हरिः ॐ ॐ शाम्ब सदाशिवाय नमः। नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। भगवते श्री नलिनेश्वराय नमः। हरिः ॐ ॐ नमः शिवाय। ॐ नमः शिवाय। हरिः ॐ ॐ भो ॐ भुवां स्वाहा। ॐ नमस्ते रुद्रमन्यवतो तैकवे नमः। राहुभ्यां मुतते नमः। जाते रुद्रशिवार्तनूरघोरा पापकाशिने तया न सन्वासं तमया गिरिशं विचाकसेः जामिकुं गिरिशान्तस्ते विभ्यस्तवे शिवाङ्घ्रित्रतां गुरुमाहि गुंशेः पुरुषं शिवेन वचसा त्वा गिरिशांसा वदामसि यथानहं सर्पमिजदयक्ष्मगो सुमना असता द्यवोचदधिवक्ता प्रथमोदय नहि सर्वाञ्जं वयं सर्वाश्च जातु धान्यो धराचेः परासुभ असौ। नमोऽस्तु सहस्राय ऋत्वानो हस्तेभ्यो करन्नमः प्रमुञ्चधनुसमुभयोर्राज्ञोर्जां यास्यते हस्तैकवः पराता भगवो बपा विजन्दनोः कपर्दिनो विशल्यो वाणवाम् उत अनेसन्नस्य जायिघभापुरुषनिखङ्गदेः जातेः कर्मेणुष्टमहस्ते बभूवते धनोः तया स्मनुषुतस्तमयक्ष्मय परिभुज परिते धन्वनो हेतिरश्मान्मृक्तविश्वतः अथौ जैकुदिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्पगो सहस्राक्षसते कुधे निशीर्जशल्याना मुखा शिवो नः बाहुभ्यां तव धन्वनो महान्तमुतमानो अर्भकं मानक्षन्तमुतमानक्षितं मानवधेः पितरमोतमातरं मानः प्रियास्तन्वो रुद्रवीरिकः मानस्तोकेतनये मान आयुकिमान् गोकुमारो अस्मेरीरिका मानो वीरानुद्रवामिनो वामहे नमः। त्वं भवाय च मयो भवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय शिवतराय च त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव बन्धनान् दितो मुक्षीय मामुतः। इमा रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः जथा समसद्विपद सुगमदे विश्वं पुष्टं रामे अस्मिन्ननाथुतः। अतः शुद्धोदकस्नानम् आचमनीयं जलं समर्पयामि। भगवते श्रीनरेश्वराय नमः। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्विनाः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णां नाम अवलिप्ता रौद्रानभोरूपाः पारजन्याः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरे स्नानार्थम्। ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनाम् उज्जयिन्यां महाकाल ओंकारं ममलेश्वरां परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करां सेतुबन्धे नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये च केदार कुस्मेशं च शिवालये। हरिः ओं ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन। हरिः ओं हिरण्यवर्णां हरिणीं सुवर्णरजस्त्रयां चन्द्रारुणमयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनभगामिनीं यस्यावरणीयं विन्देयं गामास्त्वं पुरुषाम् अश्वपूर्वामृतः मध्यां हस्तिनाद प्रमोदिनीं श्रियं देवि पव्वहे श्रीर्मां देवि जुषतां कांसोऽस्मितां रण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं तां पद्मवर्णां तामिहोपहवे श्रियां चन्द्रां प्रभाषां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमहं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतेस्तव वृक्षोऽसबिल्वः तस्य फलान् तपसानुदन्तु मायान्तरा याश्च बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मनना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं ददातु मे। हृत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं महासमृद्धिं च सर्वामृतमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणीं हेश्वरीं सर्वभूतानां तामिहोपह्वे श्रियं मनसः काममाकूर्तिं वाचतसिमसीमहे पशूनां रूपमन्यस्य। श्रीसदां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सुसिद्धानि चिकिलीतपसि मे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रारुणमयीं लक्ष्मीं जातवेदोम् आर्द्रां यः कर्णीं यष्टें सुवर्णां हिममालिनीं सूर्यारुणमयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमन्वगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्योऽस्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहूयादाज्यमन्वहं सूक्तां पत्रं च श्रीकामसतं जपेत्। ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ कात्यायन्यै च विद्महे कन्याकुमारी च धीमहि तन्नो शक्ति प्रचोदयात्। शुद्धोदकस्नानम् आचमनीयं जलम्। हरिः ओं शुद्धबालः सर्वशुद्धबालो मणिबालस्तास्मिनाः सेतः चेदाक्षोरुणस्ते रुद्राय पशुपतये कर्णासामा अपलिप्ता रौद्रा नभो रूपाः आरजन्याः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारणीं निद्रां भगवतीं विष्णोरतुलां तेजसप्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वषट्कार स्वरात्मिका स्वधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका सिता अर्धमात्रा सिता नित्या यानोच्चार्य विशेषतः त्वमेव सन्ध्या सावित्रे त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पालिते देवे त्वमत्सन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपां ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवते महादेवी महासुरे प्रकृतिस्थं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिता तुष्टिस्त्वं शान्ति क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिणी बाणा भुषुण्डे परिघायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्तुति सुन्दरे परा पराणां परमा त्वमेव परमेश्वरे यच्च किञ्चित् क्वचिद् वस्तु सदसद्वा किलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पातति यो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतुमहेश्वरः विष्णुः शरीरग्रहणामहमीशान एव च कारितास्तितस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै स्वैरुदारैर्देवि संसुता मोह्यैतौ दुराधर्षा वसुरौ मधुकैटभो प्रबोधां च जगत्स्वामी नियतामच्युतो लघो बोधश्च क्रियतामस्य हन्तु मेतौ महासुरो सर्वरूपमयं देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां। तां नमामि परमेश्वरीं महामाया जगदम्बिकायै नमः। प्रार्थना पूर्वक नमस्कारान् समर्पयामि। भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। मन्दाकिनी सलिलचन्दनचर्चिताय नन्देश्वर प्रमथनाथ महेश्वराय मन्दारपुष्पबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय। शिवाय गौरे वदनाब्जवृन्द सूर्याय दक्ष वरनाशकाय श्रीनीलकण्ठाय वृषभध्वजाय तस्मै शिकाराय नमः शिवाय। वसिष्ठकुम्भोद्भवगौतमार्य मुनीन्द्रदेवा हराय चन्द्रार्कवैश्वा नरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय शिवाय। तस्मै यकाराय नमः शिवाय। पञ्चाक्षरमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। ॐ नमिषमीशान निर्वाणरूपां विभुं व्यापकं ब्रह्मवेदस्वरूपां अजं निर्गुणं निर्विकल्पां निरीहां चिदाकाशमाकाशवासं निराकारमोङ्कारमूलां तुरीयां गिराज्ञानगोतीतमीशां गिरीशां करालं लकालं कृपालं गुणागार संसारपारं नतोऽहं तुषाराद्रिसङ्काशगौरां गम्भीरां मनोभूतकोटि प्रभाश्रीशरीरं रङ्गालिकल्लां लिनीचारुगङ्गा लसद्बालबाले दुकण्ठे भुजङ्गा चलत्कुण्डलं प्रोषुरेत जनं नीलकण्ठं दयालं सचर्माम्बरं मुण्डमालं यं शाङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकृष्टां प्रगल्भां परेशाम् अखण्डं भजम्बा कोटिप्रकाशं त्रयशूलनिर्मूलनं शूलपाणिं भजेऽहं भवानीं पतिं भावगम्यां कलातीतकल्याणकल्पान्तकारी सदा सच्चिदानन्दसन्दोहमोहापहारीं प्रसीद प्रसीद मथारेण यावत् उमानाथ पादारविन्दं भजन्ति हलोके परे वानराणां न तावत् सुखं शान्ति सन्तापनाशं प्रसीद प्रभो सर्वभूताधिवासं न जानामि। योगं जपं नैव पूजां नतोऽहं सदा सर्वदा शम्भुतुभ्यां जराज मधुकौ गताताप्यमानं प्रभो पाहि आपन् नमामीश शम्भो प्रभो पाहि आपन् नमामीश शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतोषे ये पठन्ति नरा भक्त्या तेषां शम्भो प्रसीदति प्रसीदति। ॐ सुरार्चितलिङ्गं निर्मलभाषितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं मदान् करुणाकरलिङ्गं विनाशनलिङ्गं प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं प्रणमामि सदा शिवलिङ्गं प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसूयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिर्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरको प्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितं गां कुर्वन् पुष्पशदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं। लिङ्गाष्टकमिदं पुण्यां या पठे शिवशां निधो शिवलोकमवाप्नोति शिवेन सह मोदते शिवेन सह मोदते। ॐ महादेव शिव शङ्कर शम्भो उमाकान्तहर त्रिपुरारे मृत्युञ्जय वृषभध्वज शूलिन गङ्गा धर मृडमदनारे हर शिव शङ्कर गौरीशां वन्दे गङ्गाधरमीष्णां शिवरुद्रम् पशुपतिमीशानां कलये आशेपुरीनाथां जय शम्भो शिव गौरी शङ्कर जय शम्भो जय शम्भो जय शम्भो शिव गौरी शङ्कर जय शम्भो महादेव शिव शङ्कर शम्भो उमाकान्त त्रिपुरारे। चैत्योऽङ्गय विश्ववाध्वजशूलिन गङ्गाधर मृडमदनारे हर शिव शङ्कर गौरीशां वन्दे गङ्गाधरमीशां शिवरुद्रं पशुपतिमीशानां कलये काशीपुरीनाथां। जय शम्भो शिव गौरी शङ्कर जय शम्भो जय शम्भो जय शम्भो शिव गौरी शङ्कर जय शम्भो। ॐ महादेव शिव शङ्कर शम्भो उमाकान्त हर त्रिपुरारे चैत्योऽङ्गय वृषभध्वजशूलिन गङ्गाधर मृडमदनारे हर शिव शङ्कर गौरीशां वन्दे गङ्गाधर शिवरुद्रं पशुपतिमीशानां कलये काशीपुरीनाथां। जय शम्भो शिव गौरी शङ्कर जय शम्भो जय शम्भो शिव गौरी शङ्कर जय शम्भो। महादेव शिव शङ्कर शम्भो उमाकान्त हर त्रिपुरारे चैत्योऽङ्गय वृषभध्वजशूलिन गङ्गाधर मृडमदनारे हर शिव शङ्कर गौरीशां वन्दे गङ्गाधर शिवरुद्रं पशुपतिमीशानां कलये काशीपुरीनाथां। जय शम्भो शिव गौरी शङ्कर जय शम्भो जय शम्भो जय शम्भो शिव गौरी शङ्कर जय शम्भो। ॐ महादेव शिव शङ्कर उमाकान्त हर त्रिपुरारे मृत्युञ्जय विश्वध्वजशूलिन गङ्गाधर मृडमदनारे हर शिव शङ्कर गौरीशां वन्दे गङ्गाधर शिवरुद्रं पशुपतिमीशानां कलये काशीपुरीनाथां। जय शम्भो शिव गौरी शङ्कर जय शम्भो जय शम्भो जय शिव गौरी शङ्कर जय जय शम्भो। त्रिनेत्रं च त्रिधायुधं त्रिजन्म पापसंहारं बिल्वपत्रं शिवार्पणां काशीवासिनिवासी च कालभैरवपूजनां कोटिकन्या महादानां बिल्वपत्रं शिवार्पणां विशाखैर्बिल्वपत्रैश्च अछिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि गृहाण शिवशङ्कर। ॐ नमो बिल्मिने च कवचिने च नमो वर्मिणे च बरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। ॐ भगवते श्रीनिर्णेश्वराय नमः। बिल्वपत्राणि समर्पयामि, विद्यापत्रादिकं च समर्पयामि, धत्तूरफलादिकं च समर्पयामि। ॐ नमः शिवाय। नाथं च श्रीशैले मल्लिकार्जुनाम् उज्जयिन्यां महाकालम् ओङ्कारं ममलेश्वरां परल्यां वैद्यनाथं च अगिन्यां भीमशङ्करां सेतुबन्धे तु रामेश नागेशं दारुकावने वाराणस्यां तु विश्वेशां त्र्यम्बकं गौतमीतटे हिमालये च केदारं गुस्मेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति विनश्यति। ॐ नाभ्यासेदन्तरिक्षगोषे समवर्तत व्यामोमिर्देशः श्रोत्रान्तः लोकाङ्कल्पयन्नामर्पयेत। ॐ प्राणाय स्वाहा, उपानाय स्वाहा, ज्ञानाय स्वाहा, उदानाय स्वाहा, ज्ञानाय स्वाहा, स्वाहा। पारणीयम् उत्तरापोषणमुखप्रक्षालनमस्तप्रक्षालनार्थे जलं समर्पयामि। मया देव स्थापितं पुरुषस्तव शीलमेव फलावाप्तिर्भवेत् जन्मनि जन्मनि। आत्मनीयं जलं समर्पयामि। प्रार्थनापूर्वक नमस्कारान् समर्पयामि। आरार्तिक्यम् ॐ ब्रह्ममनसो जातश्चक्षोः सूर्यो अजायत श्रोत्रादवाम् जायत। ॐ। तेरी आरती, राम तेरी आरती भयभंजना तेरी आरती, राम तेरी आरती मैं तेरी आरती, राम तेरी आरती है ज्योतिर्मय तेरी आरती, राम तेरी आरती भगवान तेरी आरती, राम तेरी आरती भगवान तेरी आरती, राम तेरी आरती गुरुदेव तेरी आरती, राम तेरी आरती गुरुदेव तेरी आरती, राम तेरी आरती महाराज तेरी आरती, राम तेरी आरती महाराज तेरी आरती। चरणन केरो भरोसो न चरणन केरो, श्रीवल्लभनखचन्द्र श्रीवल्लभनखचन्द्र केरो भरोसो न चरणन केरो, साधन और नहीं आखरी में, साधन और नहीं आखरी में, तेरो भरोसो न चरणन केरो, न चरणन केरो भरोसो न चरणन केरो, कहे विजयांधरो, कहे दुविधयांधरो, तेरो भरोसो न चरणन केरो, चरणन केरो भरोसो न चरणन केरो। शिव ओंकार बोले हर शिव ओंकार, पंचानन राजे, गरुड़ासन वृषवाहन साजे, ओम हर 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 महादेव। ओ भुज चार चतुर भुज दस भुज अति सोहे, और दस भुज अति सोहे, तीनों रूप निरखता शंकर रूप चमकता त्रिभुवन जन मोहे, ओम मदलेपन चंदन मृग मद शोभित भोले शशिकारी, ओम हर हर महादेव। श्वेतांबर पीतांबर बाघांबर अंगे, भोले बाघांबर अंगे, सनकादिक ब्रह्मादिक सनकादिक ब्रह्मादिक भूतादिक संगे, ओम चक्र त्रिशूलधर, बोले चक्र त्रिशूलधर, करता जग हरता दुख सुख करता जग पालन करता, ओम हर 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 महादेव। ब्रह्म योगिनी गावत नृत्य करत भय, बोले नृत्य करत भैरो, आजत ताल मृदंगा भजव ढोल मृदंगा वाजत डमरू, ओम हर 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 महादेव। नाथ विराजे नंद ब्रह्मचारी, बोले नंद ब्रह्मचारी, उठ भोग लगावत शंकर दर्शन पावत महिमा अति भारी, ओम हर हर विवेक, बोल जानत विवेक, प्रणवाक्षर के मध्य, ओम अक्षर के मध्य तीनों एक, ओम हर हर महादेव। आरती जो कोई नर गावे, बोले प्रेम सहित गावे, कहत शिवानंद स्वामी मन भजत हर स्वामी मन वांछित फल पावे। ओम हर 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 महादेव। जय शिव ओंकार बोले हर शिव ओंकार। हे बोले पार्वती का प्यार, हे बोले देव प्यार, बोले देव प्याला। जटा बाला जटा में गंगा विराजत, मस्तक पर चंद्रमा राजत, ऊपर जलधार। बोले हर शिव ओंकार, हे बोले पार्वती के प्यारा, बोले बिंदे मत बाला, बोले भूरी जटा वाला। जटा में गंगा विराजत, मस्तक पर चंद्रमा राजत, ऊपर जलधारा। ओम हर हर महादेव। करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितां नमामि। मङ्गलं भगवान्, मङ्गलं गरुडध्वज, मङ्गलं पुण्डरीकाक्ष, मङ्गलाय स्तनोहरे। शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। माता च पिता त्वमेव, त्वमेव बन्धो च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि याद्यात् सकलां परस्मै नारायणाय समर्पयामि। अच्युतं केशवं रामनारायणं कृष्णदामोदरं श्रीवासुदेवं भजे। माधवं गोपिकावल्लभं हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे। काजलं सिन्धुपात्रे सुरतुर्वर्षाकाले कने पात्रमूर्वे विकलित्वा शारदा सर्वकालं तदपि तव गुणानां ईश पारन्नयाति। पात्रमध्ये स्थितं तोयं गामितं गगनोपरि अङ्गलग्नं मनुष्याणां सर्वं पापं व्यपोहति। शीतलीकरणां पुष्पै देवताभिवन्दनां आत्माभिवन्दनां रक्षालनां ॐ जज्ञेन यज्ञमयजन्त देवास्तान् धर्माणि सन्नाते हराकं महिमानः जन्ति यत्र पूर्वे साध्याः शान्ति देवाः। ॐ राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे। मे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ जङ्गाभ्यां सौरं राज्यं वैराज्यं पारमेष्ठयं राज्यं महाराज्यम् आधिपत्यं समन्तपर्याये स्यात्। सार्वभौमाः सर्वायुषां तत्परार्धा समुद्रपर्यन्ताय एकराडिति तदप्येष श्लोको विगीतो मरुतः परिवेष्टारो मरुतस्यावशन् गृहे कामप्रेर्विश्वे देवा सभासद इति। अस्य विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्तात् सम्बाहुभ्यां धमति सम्पदत्र या वा भूमि जनयन्तदेव एकः। हरिः ओम्। एकदन्ताय विद्महे प्रदुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। हरिः ओम्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ महाहीनन्दराय विद्महे वाय धीमहि तन्नो कृष्णः प्रचोदयात्। नन्दनाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। हरि ओम्। कृताय विद्महे वल्लभाय धीमहि तन्नो प्रचोदयात्। हरि ओम्। दिव्यै च विद्महे अन्यै च धीमहि तन्नो सरस्वती प्रचोदयात्। ॐ कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो दुर्गे प्रचोदयात्। न्यै च विद्महे कपालिन्यै च धीमहि तन्नो काली प्रचोदयात्। ॐ अस्त्राय विद्महे स्तम्भनबाणाय धीमहि तन्नो बगला प्रचोदयात्। ॐ देवकीनन्दनाय विद्महे देवाय धीमहि तन्नो कृष्णः प्रचोदयात्। ॐ अधिष्ठानाय विद्महे शब्दब्रह्माय धीमहि तन्नो प्रचोदयात्। ॐ सत्यानन्दाय विद्महे परब्रह्माय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ त्रिनाथाय विद्महे मूर्तये च धीमहि तन्नो गुरुः प्रचोदयात्। ॐ ब्रह्मानन्दाय विद्महे माय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ विद्महे ब्रह्माय धीमहि तन्नो गुरुः प्रचोदयात्। ॐ शङ्कराचार्यं केशवं बादरायणं स्तोत्रभाषिकृतौ वन्दे भगवन्तौ पुनः पुनः कमलेभ्यो नमः। पुरुषाय विद्महे देवाय धीमहि तन्नो रुद्रः प्रचोदयात्। वन्दिकाकुलचन्द्रकपाटलाब्जे पुन्नागजातिकरवीरसालपुष्पे प्रवालतुलसेदलमन्दरे स्वां पूजयामि जगदेश्वर मे प्रसीदां। स्वस्ति साङ्गाभ्यां सपरिवाराभ्यां सशक्तिकाभ्यां सायुधाभ्यां सवाहनाभ्यां श्रीगणेशाम्बिकाभ्यां नमः। श्रीमहेश्वराभ्यां नमः। करुणकमलेभ्यो नमः। पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिं मया दत्त गृहाणेश्वरीं पुष्पाञ्जलिं पुष्पां समर्पयामि। नमस्करोमि वाक्येन कर्मणा सिद्ध्यर्थं शां सदा शिवाय ईश्वराय प्रियं विष्णवे नमः। विष्णवे श्री ब्रह्मार्पणमस्तु। श्री ब्रह्मार्पणमस्तु। श्री ब्रह्मार्पणमस्तु। सखाय नमः। ॐ अतः हरिः ओम्। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शिवशक्तिस्वरूपाय ईश्वराय नमः। अतः।